श्रियपतेः पुरुषोत्तमस्य अखिलहेय प्रत्ययनीक कल्याण गुणाकरस्य अवाप्त समस्त कामस्य निखिल जगदुद्भव स्थिति संहारकारकस्य सर्वकैङ्कर्यानुरक्तभुजगशयनशायिनः सर्वज्ञस्य सर्वशक्तेः सर्वनियामकस्य श्रीभूनीलाकरकमल संवाह्यमान चरण नलिन युगलस्य श्रीवैखानस प्रशंस्यमान पंचविध व्यूहात्मकस्य साधुजन प्रार्थना सार्थकीकरण चरण वैभवोद्भासितस्य सेव्यमान मुनिजन कृतयारविंद निवास रसिकस्य सकल चराचर दुरित सुलभ परार्चावतारधारिणः परम पुरुषस्य भगवतो नारायणस्य परव्यूग विभव अंतर्यामि निर्चर्चा स्वरूप रूपधारिणः परम पुरुषस्य भगवतो नारायणस्य श्री भूम्नीला समेतस्य श्री वेंकटेश्वर स्वामिनः धनुर्मास महोत्सवे श्री पुष्पयाग महोत्सवे स्वामिनः विशेष तुलसीदल आराधनं करिष्ये। ओम तच्चं योरावृणीमहे गातुं यज्ञपतये स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्ते गातु भेषजमो सिन्नो अस्त्वद्विपदे सिञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यधिस्तद्दशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यस्य भव्यं उतामृतत्वस्येषानघ यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वभूतेत्पुरुषः पादोऽस्येकः भवात् पुनः ततो विश्वं यक्रामते शासनानशने अभि तस्मात् विराड जायत विराजो अधिपूरुषः स जातो अत्यरिष्यत पश्चात् भूमि मधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्याशीताद्यो ग्रीष्म यद्मशरद्धविः सप्तास्यासन् परितयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अभग्नं पुरुषं पशुं तं यज्ञं बलिः प्रोक्षन् पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्माज्जज्ञात् सर्वहुतः संभृतं वृषद సదాత్మం కేశవ ప్రియేణ పరమాత్మకి చాలా ప్రీతివంతమైనటువంటి దళములలో తులసి అమృతత్వం కలిగినటువంటిది. యన్మూలే సర్వతీర్థాని యన్మధ్యే సర్వదేవతాః యదగ్రే సర్వవేదాశ్చ తులసీం త్వాం నమామ్యహం.